नभस्तवान्तभुवनब्रह्माण्डमाभिस्फुरत् ज्योतिष्पाटिकलिङ्गमौलिविलसत्पूर्णेन्दुवाङ्गामृतैः हस्तोदाप्लुतमेकमीशमनिशम् रुद्रानुवाकाञ्जपन् ध्याये दीक्षितसिद्धये ध्रुवपदम् विप्रोऽभिषिञ्चेत् शिवम् ब्रह्माण्डम् व्याप्तदेहाभसितहिमरुचा भासमाना भुजङ्गैः कण्ठे कालाश्चपर्दाः कलितशशिकलाश्चण्डकोदण्डहस्ताः त्र्यक्षा रुद्राक्षमालासु ललितमुषुशाम्भवामूर्तिभेदाः रुद्राश्रीरुद्रसूक्तप्रकटितविभवानः प्रयच्छन्तु सौख्यम् ॐ नमो भगवते रुद्राय ॐ नमस्ते रुद्रमन्यवभूतो वैषवे नमः नमस्ते अस्तु धन्वने बाहुभ्यामुतते नमः या तरिषः शिवतमा शिवम् बभूवते धनुः शिवा शरव्या यातभतया न रुद्रमृडया या ते रुद्रशिवा तनोरघोरा पापकाशिनी त्वया नस्तनुभाषन्तमया गिरिशन्ताभिजागसीः यामिषम् गिरिशन्तहस्ते बिभर्षस्तवे शिवाङ्गिरित्रताम् कुरुमाहि पुंसीः पुरुषम् जगत् शिवेन वचसा त्वा गिरिशाच्छा वदामसि यथा नः सर्वमिज्जगदयक्ष्मकुम् सुमना असत् अध्यवोचदधिभक्ता प्रथमो देव्योऽभिषक् अहीकुश्च सर्वाञ्जम्भयन् सर्वाश्च यातु धान्यः असंयस्ताम्रो अरुण उत बभ्रुः सुमङ्गलः ये चेमागुम् रुद्रा अभितो दीक्षुश्रिताः सहस्रशो वैशागुम् हेरयीमहे असंयो भसर्पतिनीलग्रीभो विलोहितः उदैनम् गोपा अदृशन्नदृशन्नुदहार्यः उदैनम् विश्वाभूतानि सदृष्टो मृडयादिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीढुषे अधो ये अस्य सत्त्वानोऽहम् तेभ्यो करम् नमः प्रमञ्चधन्वनस्त्वमभयोरार्तियोज्याम् याश्च देहस्त इषभः पराता भगवो मम अवदत्य धनुस्वरम् सहस्राक्षसते सुधे विशील्य श्रीयानाम् मुखा शिवो नः सुमना भव विज्यन्धनः कपद्दिनो